मलविकरणाय नमः बिल्वदलैः पूजयामि इदमन्त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् आश्वेश्यत्रिनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् ॐ निधनवदये नमः ॐ निधनवदान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्य स्थापयति मानिमन्त्रं पवित्रं बलाय नमः धूपमाघ्रापयामि दीपं दर्शयामि भवदेवान्तरं शुद्धात्मीयं समर्पयामि इति नीराजनं ॐ सम्राजं च घोरेभ्य इति नीराजनं घोरेभ्यो घोरेभ्यो घोरघोरदरेभ्यः नरेभ्यः सर्वसुरेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः आनन्दनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि नमस्कारां समर्पयामि महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्सुरो नमः अन्तःसरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं पुरस्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्म त्वं प्रजापतिः त्वं तदा पापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदाशिवो श्रीमङ्गलगौरी देवी समेत वैशाखेश्वर स्वामिने नमः गौरी निमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे वैशाखेश्वर स्वामिने नमः वेदोक्त सुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणं करोति यानि कानि च पापानि जन्मान्तराणि च प्रदक्षिणं पापोऽहं पापकर्माहं पापात्मा पापसम्भवः नाहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो महेश्वर दक्षिणपूर्वक नमस्कारां समर्पयामि शिरसा दृष्ट्या मनसा वचसा तथा पद्याङ्गलाभ्यां करणाभ्यां गुणामोष्टाङ्गमुच्यते साष्टाङ्गपूर्वक पञ्चाङ्गनमस्कारां समर्पयामि राजोपचारान् छत्रमिति छत्रं छत्रं धारयामि नित्यो जातं प्रवध्यामि सत्यो जाताय वै नमो नमः भवेनादिभवे भवस्वमान् भवोद्भवाय नमः चामरमिति चामरं चामरं वीजयामि हालेयाचलमिन्दुकुन्दधवरङ्गो क्षीरमेरप्रभम् भस्माभ्यग्नमनङ्गदेहदहनज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपदैरभ्यच्युतं योगिभिः वन्देऽहं सकलङ्गलङ्गरहितं स्थाणोर्मुखं पश्चिमम् सम्भ्रायञ्ज विराजञ्ज विश्रेर्याचलो गृहे लक्ष्मीराष्ट्रस्य या मुखे दयामासगं सामरं वीजयामि दर्पणमिति दर्पणं दर्पणं दर्शयामि ह्रीं ह्रौं नमः शिवाय
मध्यं घोषयामि समस्त राजोपचारां शक्योपचारां भक्त्योपचारां सर्वोपचारां पूजां समर्पयामि सर्वेषां गोत्राणां यजमानानां क्षेमस्थैर्यविजयायुरारोग्य ऐश्वर्याभिवृद्धिरस्तु यजमानस्य श्रीमान् कौशिकगोत्रोद्भवस्य रामकृष्णप्रसादनामधेयस्य इंदिरानामधेयत्याः चिरञ्जीवत्याः कृष्णकौशिकनामधेयत्याः क्षेमस्थैर्यविजयायुरारोग्यैश्वर्याभिवृद्धिरस्तु मनोवाञ्छाफलसिद्धिर् समस्तकार्यदिग्विजयसिद्धिरस्तु आवाहनं नयानामि यजमानस्य पराशरगोत्रोद्भवस्याः वैङ्कटनारायणमूर्तिनामधेयस्य रत्नकुमारीनामधेयत्याः दिवाकरनामधेयस्य श्रीविद्यारायणनामधेयत्याः सहकुटुम्बस्य क्षेमस्थैर्यविजयायुरारोग्यैश्वर्याभिवृद्धिरस्तु आवाहनं नयानामि विसर्जनं पूजाविधं नयानामि शम्यदा परमेश्वर श्री मंगलगौरी देवी समेत वैशाखेश्वरा सुप्रीता सुप्रसन्ना वरदा भवन्तु वैशाखेश्वर पाधारिन्दार्पणमस्तु ఓం నమః శివాయ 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 ఓం నమః శివాయ